निगमाय सुकर्म बोधिने मुनये जैमिनये च सूत्रिणे शबराय च भाष्यकारिणे नम ईशाय कुमारिलात्मने सूर्यनारायणं वंदे देवीं त्रिपुरसुंदरीं गुरून् अधिगतार्थाश्च निरन्तरमहं भजे। प्रतिपत्तिकर्मणः विचारः चलति। इडाभक्षणादिकं प्रतिपत्तिकर्म इत्युक्तम्। उपयुक्तस्य द्रव्यस्य आकीर्णकरस्य निवर्तकं कर्म यदस्ति तदेव प्रतिपत्तिः। यथा प्रधानयागे यस्य कस्यापि हविषः उपयोगः क्रियते, अवशिष्टं यत् हविः भवति तस्य हविषः प्रक्षेपः अर्थात् भक्षणरूपेण विनियोगः क्रियते। अतः इडाभक्षणं प्रतिपत्तिकर्म। अवशिष्टद्रव्यस्य आकीर्णकरस्य संस्कारकं कर्म भवति इडाभक्षणम्। अतः इदं प्रतिपत्तिकर्म। एवं यागकाले दक्षिणादानात् पूर्वं या कण्डूतिः, तादृश कण्डूत्यपनोदनार्थं या कृष्णविषाणा विनियुक्ता, तस्याः गर्ते स्थापनं, चात्वालनामके गर्ते स्थापनं प्रतिपत्तिः इत्युक्तम्। एवं चतुरवत्तं जुहोति इति वाक्यविहितः होमः अपि प्रतिपत्तिः इति उदाहरणं दत्तं। तदुपरि प्रश्नः क्रियते, ननु इडाभक्षणस्य प्रधानयाग उपयुक्त आकीर्णकर पुरोडाश द्रव्य प्रक्षेपात्मकत्वात् प्रतिपत्तित्वं युक्तम्। इडाभक्षणं प्रतिपत्तिकर्म भवितुम् अर्हति। कुतः? प्रधानयागे यद्द्रव्यम् उपयुक्तम्, आकीर्णकरञ्च यद्द्रव्यमस्ति पुरोडाशः, तादृश पुरोडाशस्य प्रक्षेपरूपः भवति इडाभक्षणम्। नाम प्रधानयागे अवशिष्टस्य पुरोडाशस्य यत् भक्षणं क्रियते तदेव प्रतिपत्तिकर्म भवति। एवं इडाभक्षणोदाहरणे प्रतिपत्तिलक्षणस्य समन्वयो भवति। परन्तु होमस्य तु याग उपयुक्त द्रव्यसंस्कारत्वाभावात् कथं प्रतिपत्तित्वं? चतुर्वत्तं जुहोति इति वाक्येन होमः विहितः। तादृश होमः प्रतिपत्तिः कथं भवितुम् अर्हति इति प्रश्नः। यतः होमस्तु यागकालीनः, यागोत्तरकालीनः न भवति। यस्मिन् समये यागः प्रचलति तस्मिन् समये एव होमः अपि प्रचलति। अतः यागे यद्द्रव्यम् उपयुक्तमस्ति तस्य द्रव्यस्य प्रक्षेपः होमे न क्रियते। उभयोः समानकालत्वात् यागकाले एव होमः चलति। अतः यागे उपयुक्तं यद्द्रव्यमस्ति तस्य निक्षेपः इति वक्तुं न शक्यते। अतः इदं कर्म प्रतिपत्तिकर्म कथं भवति इति प्रश्नः। अयं प्रश्नः कथम् उत्थितः इत्युक्ते, होमस्य यागसमानकालीनत्वेन। होमः यागकालीनः, यागसमये एव होमः क्रियते। अतः यागे उपयुक्तस्य द्रव्यस्य इत्यादि लक्षणसमन्वयः न भवति। अतः होमः कथं प्रतिपत्तिकर्म इति प्रश्नः। होमसंस्कार्यस्य चतुरवत्तादेः उपयुक्तत्वाभावात्, चतुरवत्तं यद्द्रव्यमस्ति तद्द्रव्यम् उपयुक्तं नास्ति। अतः होमेन संस्कारः भवति इति वक्तुं न शक्यते। वस्तुतः प्रतिपत्तिकर्म संस्कारकं कर्म। अतः होमेन संस्कारः भवति इति वक्तुं न शक्यते। अतः चतुरवत्तहोमः प्रतिपत्तिकर्मः कथम् इति प्रश्नः। अत्र इदं समाधानम्। उपयुक्तसंस्कारमात्रं प्रतिपत्तिः, न तु प्रधानयाग उपयुक्तत्वम्। यत्र कुत्रापि यागकर्मणि
उपयुक्तस्य द्रव्यस्य संस्कारः एव प्रतिपत्तिः इति लक्षणं, न तु प्रधाने यागे उपयुक्तस्य द्रव्यस्य संस्कारः इति। एवं यत्र कुत्रापि यागकर्मणि द्रव्यस्य विनियोगः जातश्चेत् तदुत्तरं कर्म प्रतिपत्तिकर्म इति वक्तुं शक्यते, न तु प्रधानोत्तरभाविनां कर्मणामेव प्रतिपत्तित्वम् इति लक्षणं नास्ति। तथा सति पशोः विशसनानन्तरं वपारदयाद्युद्धरणकालकर्तव्यस्य लोहितशकृन्निरसनस्य प्रतिपत्तित्वाभावप्रसङ्गात् यागार्थं हृदयादिकम् अपेक्षते। हृदयादिकं पशोः विशसनेन प्राप्यते। वपारदयादि उद्धरण समकाले लोहितादीनाम् उत्पत्तिः भवति, रक्तादीनाम् उत्पत्तिः भवति। तादृश रक्तस्य निरसनं कर्तव्यं। लोहितं निरस्यति शकृत् सम्प्रवध्यति इति वाक्येन एतादृशं कर्म विहितम्। एवं लोहितनिरसनं शकृत् सम्प्रव्यादः इत्यादिकं प्रतिपत्तिकर्म न भवति एतादृशलक्षणस्य स्वीकारे। कुतः इत्युक्ते प्रधानयागे उपयुक्तस्य द्रव्यस्य आकीर्णकरस्य संस्कारः इति स्वीक्रियमाणे लोहितसम्प्रव्यादः इत्यादिकं प्रधान उत्तरकाले न क्रियते, केवलं हृदयादि निष्कासनसमये एव क्रियते। अतः इदं कर्म प्रतिपत्तिकर्म न स्यात्। यागे उपयुक्त द्रव्य प्रक्षेपरूपत्वाभावात्। पुनः प्रधान यागोत्तरकाले लोहितनिरसनम् इत्यादिकं न जातम् इति एकः अंशः। लोहितादिकं प्रधानयागे न उपयुक्तम्, अतः यागोपयुक्तद्रव्यप्रक्षेपरूपत्वं नास्ति। एवं एतादृशकारणात् एतादृशं लक्षणं न स्वीकर्तव्यम्, अपि तु क्वचन उपयुक्तद्रव्य संस्कारमात्रं प्रतिपत्तिः इत्येव स्वीकर्तव्यम्। तथा कृष्णविषाणा प्रासनस्यापि प्रतिपत्तित्वं न स्यात्। कृष्णविषाणा चात्वालनामके गर्ते निक्षिप्यते, तदपि प्रतिपत्तिकर्म न स्यात्। कुतः इत्युक्ते कृष्णविषाणा साक्षात् प्रधानयागे न विनियुक्ता। यागांगभूत कंडूयन उपयुक्तत्वेपि यागे उपयुक्तत्वाभावा। यागस्य काले या कंडूतिः जाता तादृश कंडूतेः अपनोदनार्थमेव कृष्णविषाणा विनियुक्ता। प्रधानयागे देवतोद्देशेन द्रव्यत्यागरूपे यागे कृष्णविषाणायाः उपयोगः न जातः। अतः कृष्णविषाणा प्रासनम् इति यदस्ति तत् प्रतिपत्तिकर्म न स्यात्। अतः यत्र क्वचन उपयोगमात्रं विवक्षितम्। अतः यागकर्मणि यत्र कुत्रापि विनियुक्तस्य द्रव्यस्य आकीर्णकरस्य संस्कारः प्रतिपत्तिकर्म इत्येव स्वीकर्तव्यम्। यत्र क्वचित् उपयोगस्तु अत्रापि अस्ति। एवं चतुर्वत्तहोमेपि यत्र कुत्रापि उपयोगः यागकर्मणि इति स्वीक्रियते चेत् तादृशद्रव्यस्य विनियोगः यत्र कुत्रापि अस्ति। अतः प्रधानयागोत्तरभाविनामेव प्रतिपत्तित्वम् इति न स्वीकर्तव्यम्। वपारदयादि उद्धरणेन उपयुक्तस्य पशोः सम्बन्धिनः शकृत् लोहितस्य आकीर्णकरस्य प्रतिपत्त्यपेक्षत्वात्। वपारदयादीनां
उद्धरणानन्तरं शकृत् इत्यादीनाम् उत्पत्तिः भवति। तच्च आकीर्णकरं हविः द्रव्यं पशुसम्बन्धी च वर्तते। अतः प्रतिपत्त्यपेक्षा वर्तते। यतः वपाधिकं यागे विनियुक्तं द्रव्यं यागीयं हविः भवति। अतः तस्य तत्सम्बन्धी द्रव्यं भवति लोहितादिकम्। अतः प्रतिपत्ति अपेक्षा वर्तते। एवं यथा कथंचित् उपयोगः होमस्थलेपि अस्ति। अतः यत्र कुत्रापि होमकर्मणि यागकर्मणि विनियुक्तस्य द्रव्यस्य आकीर्णकरस्य निवर्तकं कर्म इत्येव स्वीकर्तव्यम्। एवं प्रतिपत्तिलक्षणं ग्रन्थे प्रतिपादितं। तत्समनन्तरं प्रतिपत्तिकर्मणः भेदाः उच्यन्ते। तथा हि प्रतिपत्तिः त्रिधा: प्रधान उत्तरकाल, प्रधान समकाल, प्रधान पूर्वकाल चेति। एवं प्रतिपत्तिकर्मणः विभागत्रयं वर्तते। प्रधान यागस्य अनुष्ठानानन्तरं क्रियमाणं, प्रधानकर्मणः अपेक्षया पूर्वं क्रियमाणं, प्रधानकर्मणः समकाले एव क्रियमाणम् इति प्रतिपत्तिकर्म त्रिविधं भवति। अत्र आद्या इडाभक्षणादिका आद्या प्रतिपत्तिः। प्रतिपत्तिकर्मणः प्रथमः विभागः भवति प्रधान उत्तरकाल इति। प्रधानकर्मणः समनन्तरम् अनुष्ठीयमाना प्रतिपत्तिः भवति इडाभक्षणं। प्रधानयागस्य अनुष्ठानं कृत्वा अवशिष्टं यत् हविः अस्ति तस्य विनियोगः इडाभक्षणे क्रियते। अतः प्रधान उत्तरकाला प्रतिपत्तिः भवति इडाभक्षणम्। प्रधान समकाला होमादिका यागकाले एव होमः अपि क्रियते। अतः होमः प्रधान समकाला प्रतिपत्तिः। तथा हि कथमिति निरूपणं क्रियते। दर्शपूर्णमासप्रकरणे श्रूयते। एवं प्रकरणे श्रुतमस्ति सकृत् उपस्तृणाति द्विर्हविषो अवद्यति सकृत् अभिगारयति चतुरवत्तं जुहोति इति। नाम अवदानात् पूर्वम् अवत्ता हविषः धारणं यस्मिन् पात्रे क्रियते तस्मिन् पात्रे एकवारं घृतस्य निक्षेपः क्रियते, तदेव उपस्तरणम् इति उच्यते। एवम् एकवारम् उपस्तरणं कृत्वा द्विवारं हविषः अवदानं कृत्वा तत् संस्थाप्य तदुपरि पुनः अभिगारणं क्रियते घृतेन, तदेव सकृत् अभिगारयति इत्येन उक्तम्। एवं चतुर्वारं जातं, द्विवारं घृतस्य स्थापनं, द्विवारं हविषः स्थापनं मेलयित्वा चतुर्वारं जातम्। एवं चतुरवत्तं जुहोति। एवं चतुर्वारम् अवत्तस्य हविषः होमः कर्तव्यः इति विहितमस्ति। अत्र चतुर्वत्तवाक्ये होमानुवादेन चतुर्वत्तद्रव्यं तत्साधनत्वेन न विधीयते। चतुर्वत्तं जुहोति इति विधानात् चतुर्वत्तं यद् द्रव्यमस्ति तादृश द्रव्यं होमस्य साधनं न भवति। कुतः इत्युक्ते होमस्य प्राप्तत्वेन होमस्य अप्राप्तत्वेन अनुवादः सम्भवात्। यतः यागे होमस्य प्राप्तिः न भवति। अतः यागप्रकरणे होमस्य अप्राप्तत्वात् प्राप्तस्यैव अनुवादः, अप्राप्तस्य अनुवादः न भवति। अतः होमम् अनूद्य चतुर्वत्तद्रव्यस्य विधानम् इति वक्तुं न शक्यते। अतः होमसाधनं चतुर्वत्तद्रव्यं न भवति। न च यदाग्नेयवाक्यात् होमप्राप्तिः। यदाग्नेयो अष्टाकपालो अमावास्यायां पौर्णमास्यां च अच्युतो भवति इति यद्वाक्यमस्ति तदेव वाक्यं होमप्रापकं खलु इत्युक्ते तद्वाक्यं यागप्रापकम्।
आग्नेय यागविधायकं वाक्यं होमप्रापकं वाक्यं न भवति। अतः होमस्य प्राप्तिः एतावता न जाता। तद्वाक्यस्य यागविधायकत्वात् यागविधायकं वाक्यं भवति यदाग्नेयो अष्टाकपालो इति दर्शपूर्णमासप्रकरणस्थं वाक्यं। न च यागहोमयोः अभेदः इति वाच्यं। यागहोमयोः भेदः नास्ति खलु, द्वयमपि एकमेव खलु इत्युक्ते इदं न युक्तं। यतः देवतोद्देशेन द्रव्यत्यागस्य यागशब्दार्थत्वात् देवतामुद्दिश्य द्रव्यस्य त्यागः क्रियते चेत् सः यागः भवति। प्रक्षेपविशिष्टस्य यागस्य होमशब्दार्थत्वात्। तर्हि होमः नाम किम् इत्युक्ते यागः एव, परन्तु प्रक्षेपांशविशिष्टः, प्रक्षेपसहितः यागः भवति होमः। अग्नौ प्रक्षेपः इति यः अंशः अस्ति तादृश अंशविशिष्टः भवति यागः। तत्र आग्नेयचोदनया यागस्य प्राप्तत्वेपि प्रक्षेपांशस्य शक्त्या अप्राप्तत्वेन अनुवादः सम्भवात्। आग्नेयचोदनया यागस्य प्राप्तत्वेपि आग्नेयविधिः यागप्रापकः यागबोधकः, प्रक्षेपांशस्य शक्त्या अप्राप्तत्वेन शक्त्या तद्वाक्यं होमस्य प्रापकं न भवति। अतः अनुवादः सम्भवः। प्राप्तस्यैव अनुवादः, अप्राप्तस्य अनुवादः न भवति। किन्तु उपस्तरण द्विरवदान अभिगारण वाक्यैः प्राप्तं चतुरवत्तम् उद्दिश्य तत्संस्कारत्वेन प्रक्षेपः जुहोतीत्यनेन विधीयते। एवं उपस्तरणवाक्यं सकृद उपस्तरणाति यद्वाक्यमस्ति, द्विर्हविषो अवद्यतीति द्विरोदानवाक्यमिदस्ति, सकृद अभिगारयति इति अभिगारण विधायकवाक्यमिदस्ति। तादृश त्रिभिः वाक्यैः प्राप्तं चतुरवत्तम् उद्दिश्य तादृश अवत्तद्रव्य संस्कारत्वेन प्रक्षेपरूपः होमः विधीयते। सः संस्कारः प्रतिपत्तिरूपः। एवं प्रधानयागे विनियुक्तस्य आकीर्णकरस्य द्रव्यस्य संस्कारः इति न वक्तव्यं। यत्र कुत्रचित् यागादिकर्मणि विनियुक्तस्य द्रव्यस्य आकीर्णकरस्य संस्कारकं कर्म इत्येव वक्तव्यं। तेन चतुर्वत्तद्रव्यम् उद्दिश्य होमरूपसंस्कारः विद्यते इत्यतः प्रतिपत्तिकर्मत्वं सम्भवति। अग्नेजुष्टम् अभिगारयामि इत्यादि निर्देशैः यागांगभूत अग्न्यादि देवतार्थतया यथा कथंचित् उपयुक्तस्य पुरोडाशस्य अपेक्षतया तदवयवद्वय अवदान कर्मक प्रक्षेपस्य प्रतिपत्तिकर्मत्व औचित्यात्। एवं चतुर्वत्तं जुहोति इति वाक्येन यः होमः प्राप्तः सः होमः अपि प्रतिपत्तिकर्म इत्येव अंगीकर्तव्यं, तदेव उचितं योग्यं। कुतः अग्नेजुष्टं अभिगारयामि, अभिगारणसन्दर्भे हे अग्ने तुभ्यम् अभिगारणं करोमि इत्यर्थकमन्त्रेण अभिगारणं क्रियते। एवं देवतामुद्दिश्य अभिगारणम् इत्यादिकम् अवदानादिकं कृतमस्ति। अतः देवतोद्देशेन कृतस्य द्रव्यस्य संस्कारः अपेक्षितः। अतः अपेक्षानुसारेण कृतं संस्काररूपं कर्म प्रतिपत्तिकर्म भवति इत्यादि निर्देशैः यागांगभूत अग्न्यादि देवतार्थतया। एवं अभिगारणादिकं यागांगभूत अग्न्यादि देवतार्थं क्रियते। यथा कथंचित् उपयुक्तस्य पुरोडाशस्य। एवं पुरोडाशस्य यथा कथंचित् उपयोगः जातः, प्रधानयागे एव जातः इति नापेक्षितं। पुरोडाशस्य प्रतिपत्त्यपेक्षया तद् अवयवद्वय व्यवधान कर्मक प्रक्षेपस्य व्यवधानरूपं कर्म यदस्ति तत् यागीयं कर्म, यागस्य अवयवरूपं कर्म। अतः तादृशकर्मणि विनियुक्तं द्रव्यम् इत्यतः तादृशद्रव्यस्य प्रतिपत्त्यपेक्षा वर्तते। अतः होमरूपः प्रतिपत्ति कर्मविशेषः क्रियते।
सः संस्कारः प्रधानसमकालः। चतुर्वत्तं जुहोति इति यः होमः क्रियते सः होमः प्रधानयागकाले एव क्रियते। होमो हि वषट्कृते जुहोति इति विधानात् वषट्कार उत्तरक्षणे अध्वर्युणा कर्तव्यः। होमः कदा कर्तव्यः इत्युक्ते वषट्कृते जुहोति, यदा वौषट् इति उच्चारणं क्रियते तदा एव होमः अनुष्ठीयते। वषट्कारस्य उत्तरक्षणे वषट्कारसमनन्तरमेव होमः अध्वर्युणा क्रियते। अध्वर्युः होमकर्ता भवति। यागोपि तस्मिन्नेव क्षणे, यागः यस्मिन् क्षणे होमः क्रियते तस्मिन् क्षणे एव यागोपि क्रियते। यागस्य स्मरणार्थेन वषट्कारेण स्मारितः सन् वषट्कारः यागस्यापि स्मारकः। एवं यदा वौषट् इति उच्चारणं क्रियते तदा एव होमः अध्वर्युणा क्रियते, तदा एव यागः यजमानेन क्रियते। यजमानेन अनुष्ठेयः इति तयोः योगपद्यसम्भवात् यागहोमयोः युगपत्कालीनत्वमेव सम्भवति। तदिदं सर्वप्रधानाधिकरणवार्तिके स्थितं। वार्तिककारेण तृतीयाध्यायगत अधिकरणे एतत् सर्वं निरूपितमस्ति। प्रधानपूर्वकाला प्रतिपत्तिः यथा शकृत् संप्रविध्यति, लोहितं निरस्यति। लोहितनिरसनं, शकृत् संप्रव्यादः इत्यादिकं प्रधानयागस्य अपेक्षया पूर्वमेव क्रियते। इति शकृत् संप्रवेदन लोहितनिरसने एतद्वयमपि प्रधानकर्मणः अपेक्षया पूर्वं क्रियते। इदमपि पशावनालम्भात् लोहित शकृतोः अकर्मत्वम् इत्यधिकरणे चतुर्थाध्यायगत अधिकरणे अस्य निरूपणं कृतमस्ति। उपयोक्ष्यमाणसंस्कारोऽपि अनेकविधः। उपयुक्तसंस्कारः उक्तः, उपयोक्ष्यमाणसंस्कारविषये सम्प्रति निरूप्यते। साक्षात् विनियुक्तसंस्कारः, साक्षात् विनियुक्तस्य यदुपकारकं तत्संस्कारः विनियोक्ष्यमाणसंस्कारश्चेति। एवं प्रकारत्रयं निरूप्यते। तत्र आद्यः यथा प्रथमः उदाहरणविशेषः भवति। उपयोक्ष्यमाणसंस्कारस्य आद्यः विभागः साक्षात् विनियुक्तसंस्कारः इति। तस्य उदाहरणं व्रीहीन् अवहन्ति इति। तत्र व्रीहिभिर्यजेत इत्यादि वाक्येन साक्षात् विनियुक्तव्रीहीणाम् अवहननसंस्कारो अवघातादिरूपः। साक्षात् विनियुक्तं द्रव्यं यदस्ति व्रीहिः, तादृश द्रव्यमुद्दिश्य अवहननं क्रियते। एवं साक्षात् विनियुक्तव्रीहिम् उद्दिश्य यद् अवहननं क्रियते अवघातः, सः अवघातः साक्षात् विनियुक्तसंस्कारः भवति। द्वितीयः नाम साक्षात् विनियुक्तं यद् द्रव्यमस्ति तादृशद्रव्यस्य उपकारकम् इति। तस्य उदाहरणं वत्समालभेत इति। दोहाङ्गत्वेन साक्षात् विनियुक्तस्य गोद्रव्यस्य उपकारकः यः वत्सः तत्संस्कारकमिदम् आलम्बनं। वत्सम् आलभेत इति वाक्येन विहितं कर्म भवति। आलम्बः स्पर्शः। तादृश आलम्बः वत्सस्य कर्तव्यः। यागे साक्षात् विनियुक्तं द्रव्यं भवति गोद्रव्यं, यतोहि दोहनक्रियायाम् उपयुक्तं द्रव्यं। तादृश गोरूपद्रव्यम् उपकरोति वत्सः, गोवत्सः।
तादृशवत्सम् उद्दिश्य विहितः संस्कारः भवति आलम्बः। अतः साक्षात् विनियुक्तद्रव्यस्य यदुपकारकं तत्संस्कारः इत्यस्य उदाहरणं भवति। एवं परम्परया प्रधान उपकारकं। तृतीयः यथा तप्ते पयसि दध्यानयति इति। अत्र सा वैश्वदेव्यामिक्षा इति वाक्येन तच्छब्देन निर्दिश्य। सा वैश्वदेव्यामिक्षा इति सा इति तच्छब्दः, तेन शब्देन आमिक्षाद्रव्यस्य परामर्शः क्रियते। तच्छब्देन निर्दिश्य वैश्वदेवयागाङ्गत्वेन विनियोक्ष्यमाणं यत् पयः, पयसः विकारः भवति आमिक्षा। तादृश आमिक्षा सम्पादनार्थं तप्ते पयसि दध्नः निक्षेपः क्रियते। एवं दध्यानेन यद् विहितमस्ति तत् विनियोक्ष्यमाणसंस्कारः भवति। तत् संस्कारकत्वात् विनियोक्ष्यमाणसंस्कारकं दध्यानयनम्। एवं पयसः संस्कारकं कर्म भवति दध्यानयनम्। अतः विनियोक्ष्यमाणसंस्कारस्य उदाहरणं भवति। पशुपुरुडाशयागस्तु उपयोक्ष्यमाण देवता संस्कारार्थः त्यागांशे अदृष्टार्थश्च। पशुपुरुडाशयागः इति यद्देवत्यः पशुः तद्देवत्यः पुरुडाशः इति यस्यै देवतायै पशुयागः क्रियते तस्यै देवतायै पुरुडाशयागः कर्तव्यः। एवञ्च पशुपुरुडाशयागः उपयोक्ष्यमाण देवता संस्कारः इति उभयविधः भवति। त्यागांशे अदृष्टार्थः, द्रव्यस्य त्यागः यत् क्रियते तेन अदृष्टफलं भवति। अत्र तत्संस्कार्य अग्निशोम देवतायाः वपायागे उपयुक्तत्वात्। पुरुडाशयागेन या देवता अग्निशोमीय देवता संस्क्रियते तादृश अग्निशोम देवता वपायागे विनियुक्ता। एवं उपयुक्तदेवता संस्कारः भवति पुरुडाशयागः। हृदयाद्यङ्गयागेषु उपयोक्ष्यमाणत्वाच्च। हृदयादि हविषः विनियोगः अग्निशोमदेवतायै क्रियते। अतः हृदयादि अंगयागाः ये सन्ति तादृशयागं प्रति उपयोक्ष्यमाणसंस्कारः भवति। शिष्टकृत्यागः द्रव्यांशे देवतांशे च उपयुक्तसंस्कारार्थः। शिष्टकृत्यागः उपयुक्तं द्रव्यं स्वीकृत्य क्रियते। अतः द्रव्यांशे उपयुक्त द्रव्यसंस्कारार्थः, देवतांशे च देवतांशेपि उपयुक्तसंस्कारः भवति। त्यागांशे अदृष्टार्थश्च। त्यागांशः अदृष्टजनकः। यतोहि शिष्टकृत्यागः यद्द्रव्यम् अवशिष्टमस्ति या देवता अपि पूर्वयागे उद्दिष्टा सा एव देवता शिष्टकृत्यागे अपि भवति। अतः उपयुक्तसंस्कारः देवतांशे द्रव्यांशेपि भवति। सूक्तवाकसाधनं प्रहरणमपि तथैव। सूक्तवाकः इति यः यागः विहितः सूक्तावाकेन प्रस्तरं प्रहरति इति तादृशयागोपि प्रकृत उदाहरण समानमेव भवति। उत्तमप्रयाजो यक्षमाण देवता संस्कारत्वात् तदंशे उपयोक्ष्यमाण संस्कारः। पंचप्रयाजाः सन्ति। तत्र उत्तमप्रयाजः भवति स्वाहाकारं यजति इति। समिदो यजति, तनूनपातं यजति, इडो यजति, बर्हिर्यजति, स्वाहाकारं यजति इति पंचप्रयाजाः विहिताः। तेषु अन्तिमः प्रयाजः भवति स्वाहाकारः। तत् यक्ष्यमाण देवता संस्कारार्थमेव क्रियते। अतः प्रधान यागे या देवता भवति तादृश देवता संस्कारार्थमेव अन्तिमप्रयाजः क्रियते। एवं उपयोक्ष्यमाण संस्कारः भवति। इतरांशे नाम
यागांशे तु अदृष्टार्थः, यागेन अदृष्टफलं भवति। हृदयादि हविर्यागात् पूर्वं क्रियमाणः वसाहोमः अपि वसांशे प्रतिपत्तिः, इतरांशे अदृष्टार्थम् इति ऊह्यम्। पशु मांसस्य पाचनसन्दर्भे पाचनपात्रे विद्यमानः यः पशुगतरसः भवति वसा इति, तादृशवसया अनुष्ठीयमानः होमः वसाहोमः। एवं यागार्थं यत् हृदयादि हविः, तादृश हविषा निष्पन्नं वसारूपं यद् द्रव्यम् अस्ति, तादृश द्रव्यस्य प्रतिपत्त्यर्थं वसाहोमः क्रियते। अतः प्रतिपत्तिकर्म भवति। यागः यः क्रियते सः अदृष्टजनकः भवति। एवं प्रतिपत्तिलक्षणं प्रतिपत्ति उदाहरणं च ग्रन्थे निरूपितं। केचन प्रतिपत्तिकर्मणः एवं लक्षणं वदन्ति, उपयोक्ष्यमाणसंस्कार भिन्नसंस्कारकर्मत्वं प्रतिपत्तिकर्मत्वम् इति। उपयोक्ष्यमाणः यः संस्कारः, तादृशसंस्कारापेक्षया भिन्नः संस्कारः भवति प्रतिपत्तिकर्म इति। चतुर्वत्तद्रव्यस्य होमेन भस्मीभूतस्य होमे उपयोक्ष्यमाणत्वाभावात् तद्भिन्नत्वं होमे अस्ति इति लक्षणसङ्गतिः। चतुर्वत्तहोमे भवदुक्तस्य लक्षणस्य समन्वयः न भवति इति आक्षेपं कृत्वा, तदुपरि यत्र क्वचन यागादिकर्मणि विनियोगः क्रियते चेत् तत् प्रतिपत्तिकर्म भवितुम् अर्हति इति समाधानं दत्तम्। इदानीं प्रकारान्तरेण केचन एवं समाधानं प्रयच्छन्ति। चतुर्वत्तद्रव्यस्य होमेन भस्मीभूतस्य, चतुर्वत्तहोमानन्तरं चतुर्वत्तहोमः द्रव्यसंस्कारार्थः क्रियते। चतुर्वत्तहोमः द्रव्यसंस्कारार्थः, परन्तु होमेन भस्मीभूतं यद् द्रव्यमस्ति तादृश द्रव्यस्य विनियोगस्तु न भवति चतुर्वत्तहोमे, यतः भस्मीभूतत्वात्। अतः भस्मीभूतस्य होमे उपयोक्ष्यमाणत्वाभावात् भस्मीभूतस्य द्रव्यस्य होमे विनियोगः कस्यापि द्रव्यस्य भवितुं न अर्हति भस्मीभूतत्वात्। तद्भिन्नत्वं होमे अस्ति इति। अतः चतुर्वत्तहोमः भस्मीभूतद्रव्यस्य संस्कारापेक्षया अतिरिक्तमेव कर्म अस्ति इत्यतः लक्षणसङ्गतिः इति केचन वदन्ति। अत्र अयं विशेषः। अर्थकर्मणि द्रव्यापेक्षया कर्मणः प्राधान्यम्। अर्थकर्म इति यद् उदाहरणं दत्तम् आराधोपकारकरूपं, तत् द्रव्यापेक्षया कर्मणः प्राधान्यं। द्रव्यस्य द्रव्यांशः कर्मांशः इति अंशद्वयं भवति। तत्र द्रव्यापेक्षया कर्म प्रधानमेव भवति। कर्मणि द्रव्यस्य गुणत्वात् द्रव्यं गुणः भवति, कर्म प्रधानम्। यथा अग्निहोत्रादौ द्रव्यादेः गुणत्वम्। अग्निहोत्रहोमः प्रधानः भवति, दध्यादिद्रव्यं गुणः भवति, अप्रधानं भवति। गुणकर्मणि द्रव्यस्य प्राधान्यं, गुणकर्मणि द्रव्यं प्रधानं भवति, कर्म गुणः भवति। द्रव्ये च कर्मणः गुणत्वम्। कर्म गुणः भवति। व्रीहिन् प्रोक्षति अवहन्ति इत्यादौ द्वितीयया व्रीहीणां क्रियासाध्यत्वप्रतीतेः क्रियापेक्षया द्रव्यस्य प्राधान्यं। क्रियया साध्यते द्रव्यम् इति द्वितीयविभक्त्या ज्ञायते। व्रीहीन् अवहन्ति, व्रीहीन् प्रोक्षति इति। अतः व्रीहीणां प्राधान्यं ज्ञायते। प्रोक्षणादि क्रियायाः तदपेक्षया गुणत्वं। प्रोक्षणक्रिया अवहनक्रिया गुणः भवति, व्रीहिद्रव्यं प्रधानं भवति।
पुनरपि गुणकर्म चतुर्विधं प्रकारान्तरेण गुणकर्म चतुर्विधं भवति। यथा उत्पत्ति आप्ति विकृति संस्कृति भेदात्। तत्र उत्पत्ति संस्कारः यथा अग्निन् आदधीत मंत्रविशेषैः संभारेषु आप्य आहवनीयादयः उत्पद्यन्ते इति आहवनीयादि उत्पत्ति हेतुभूत संस्कारजनकत्वात् आधानस्य उत्पत्ति संस्कारत्वम्। अग्निन् आदधीत इति वाक्येन अग्न्याधानं विहितं। विवाहानन्तरम् आधानं कृत्वा अग्निः स्थापनीयः। तस्मिन् अग्नौ एव श्रौतहोमाः कर्तव्याः भवन्ति। एवं मंत्रविशेषैः संभारेषु मंत्रविशेषस्य उच्चारणं कृत्वा विविध उपकरणैः आहवनीयः सम्पादनीयः। आधान संस्कृत संस्कारेण संस्कृतः अग्निः भवति आहवनीयः। तादृशी आहवनीयस्य प्राप्तिः आधानेन भवति। एवं आहवनीयादि उत्पत्ति हेतुभूत संस्कारजनकत्वात् आहवनीयस्य उत्पत्त्यर्थं कारणं भवति आधान संस्कारः। एवं आहवनीय उत्पादकं यः आधान संस्कारः सः उत्पत्तिकर्म भवति। आप्ति संस्कारः यथा स्वाध्यायो अध्येतव्यः इति। स्वाध्यायो अध्येतव्यः इति वाक्येन विहितं यद् अध्ययनमस्ति तत् आप्ति संस्कारः। अध्ययनेन स्वाध्यायः आप्यत इति आप्ति संस्कारोऽयम्। अध्ययनेन स्वाध्यायस्य प्राप्तिः भवति, अर्थज्ञानस्य प्राप्तिर्भवति। अतः अध्ययनेन स्वाध्यायं संस्कुर्यात् इति अस्य वाक्यस्य अर्थः। विकृतिर्यथा व्रीहिन् अवहन्ति इति व्रीहिगत वैतुष्यरूप विकृतिजनकत्वात् अवहननं विकृतिसंस्कारः। व्रीहिन् अवहन्ति इति व्रीहिम् उद्दिश्य यत् अवहननं विहितं तत् विकृतिं विकारं व्रीहिषु जनयति इत्यतः विकृतिसंस्कारः भवति। संस्कृतिर्यथा व्रीहिन् प्रोक्षति इति व्रीहिम् उद्दिश्य प्रोक्षणं यत् क्रियते तत्र नूतनद्रव्यस्य प्राप्तिर्वा अथवा उत्पत्तिर्वा अथवा विकारो वा न ज्ञायते इत्यतः एतत् किञ्चित् अतिशयं जनयति इत्येव वक्तव्यं। प्रोक्षणेन अतिशयो भवति व्रीहिषु इत्येव स्वीकर्तव्यम्। अतः संस्कृतिकर्म भवति। अत्र आधानम् अध्ययनं च स्वतन्त्रं गुणकर्म न तु कृत्वङ्गम्। आधानं यदस्ति अध्ययनं यदस्ति तत् यागं प्रति अङ्गं न भवति अपि तु स्वतन्त्रकर्म भवति। प्रोक्षणादिकं सर्वं कृत्वङ्गं गुणकर्म इति ध्येयम्। प्रोक्षणं यदस्ति अवहननं यदस्ति तत्सर्वं यागाङ्गभूत द्रव्यसंस्कारकम् इत्यतः गुणकर्म। अर्थकर्म त्रिविधं नित्यनैमित्तिककाम्यभेदात्। पुनः गुणकर्मणः विचारः जातः, इदानीम् अर्थकर्मणः विचारः। अर्थकर्म त्रिविधं भवति नित्यनैमित्तिककाम्यभेदात्। प्रतिदिनं यत् क्रियते नियतनिमित्तकं यद् भवति तद् नित्यम्, अनियतनिमित्तकं यद् भवति तत् नैमित्तिकं। कामनायां सत्यां यत् क्रियते तत् काम्यं कर्म। यावज्जीवम् अग्निहोत्रं जुहोति सायं जुहोति प्रातर्जुहोति इति जीवता पुरुषेण सायं प्रातःकालयोः नियमेन कर्तव्यतया अवगतम् अग्निहोत्रादिकं नित्यम्। अग्निहोत्रहोमः यदस्ति तत् यावज्जीववाक्येन विहितः। एवं यावज्जीवशब्दः एव नित्यकर्मणः ज्ञापकम्। एवं वीप्सयापि नित्यकर्म इति ज्ञायते। एवं अग्निहोत्ररूपं कर्म नित्यकर्म। अग्नेः पथिकृते पुरोडाशम् अष्टाकपालं निर्वपेत् इति दर्शपूर्णमास अतिपत्तिनिमित्तक पथिकृत् इष्ट्यादिकं नैमित्तिकं। पथिकृत् इष्टिः या विहिता दर्शपूर्णमासस्य
अतिपातनिमित्तं विहिता अस्ति। काले दर्शपूर्णमासयोः अननुष्ठाननिमित्ते सति इयं इष्टिः विहिता, अतः नैमित्तिकेष्टिः इयं भवति। नित्यनैमित्तिकयोः अकरणे प्रत्यवायः पापं भवति। नित्यनैमित्तिकयोः यदि अनुष्ठानं न क्रियते तदा पापं भवति। कृते फलं नास्ति इति केचित्। नित्यकर्मणः अनुष्ठाने सति नैमित्तिककर्मणः अनुष्ठाने सति किमपि फलं न लभ्यते। अकर्णे प्रत्यवायः, करणे न किञ्चित् फलम् इति केचन वदन्ति। अन्ये तु दुरितनिवृत्तिः, करणे दुरितनिवृत्तिः अकरणे दुरितप्राप्तिः इति केचन वदन्ति। नित्यनैमित्तिकैरेव कुर्वाणो दुरितक्षयम् इति वाक्यस्य प्रमाणत्वात् पापक्षयं फलम् इति केचन वदन्ति। इत्यादि वाक्यैः प्रत्यवायनिवृत्तेः फलत्वेन श्रूयमाणत्वात् न चैवं तयोरपि काम्यत्वापत्तिः फलवत्वादिति वाच्यं। काम्यकर्म एव भवति खलु, पापक्षयार्थमेव नित्यकर्म क्रियते, नैमित्तिककर्म अपि पापक्षयार्थमेव क्रियते, अतः काम्यमेव कर्म फलं भवति, फलमुत्पद्यते खलु इति प्रश्ने सति फलकामनापूर्वक अनुष्ठानाभावात् पापक्षयरूपफलार्थं नैमित्तिककर्मणः अनुष्ठानं न क्रियते। एवं पापक्षयरूपफलार्थमेव नैमित्तिकनित्यकर्मणः वा अनुष्ठानं न क्रियते इत्यतः एतत् काम्यकर्म न भवति। तत्तद्विधिवाक्ये फलकाममुद्दिश्य तदर्थसाधनत्वेन विधानाभावात् विधिवाक्येपि एतादृशफलार्थं पापक्षयादिफलार्थं नित्यकर्मणः वा नैमित्तिककर्मणः वा अनुष्ठानं कर्तव्यम् इति न विहितम्। अतः इदं कर्म काम्यकर्म न भवति। काम्यत्वानुपपत्तिः, अतः काम्यकर्म एतत् न भवति। काम्यमपि कर्म त्रिविधं। काम्यं कर्म यदस्ति तत् पुनः त्रिविधम्। ऐहिकम्, ऐहिकफलकम्, आमुष्मिकफलकम्, ऐहिक आमुष्मिकफलकं चेति। एवं इहलोके फलजनकं, परलोके फलजनकं, इहलोके परलोके च फलजनकम् इति त्रिविधं भवति। आद्यं यथा कारीर्यादि, कारीर्यष्टिः इहलोके एव वृष्ट्यादिफलार्थं क्रियते, अतः ऐहिकफलकं कर्म काम्यकर्म भवति। तत्समयवर्ती शुष्क सस्य संजीवन हेतु वृष्टिकामना क्रियते, न कालांतर भावी वृष्टिकामेन जन्मांतरीय वृष्टिकामेन वा। जन्मांतरे वृष्टिर्भवतु इति वा कालांतरे वृष्टिर्भवतु इति वा कार्यरेष्टिः न क्रियते, अपि तु तत्समये या शुष्कता संजाता तादृश शुष्कता निवारणार्थमेव इयम् इष्टिः क्रियते इत्यतः इयम् ऐहिक फलिका इष्टिः भवति। केवलम् आमुष्मिकफलकं यथा स्वर्गाद्यर्थं दर्शपूर्णमासादिकं, दर्शपूर्णमासादियागाः स्वर्गादिफलार्थं क्रियन्ते, अतः आमुष्मिकं कर्म भवति। स्वर्गस्य इहलोकभोग्यत्वाभावात्, इहलोके स्वर्गभोगः न भवति, अपि तु कालान्तरे शरीरान्तरं सम्प्राप्य अनन्तरं भोगः भवति इत्यतः आमुष्मिकं कर्म भवति। तादृश स्वर्गादिफलजनकं कर्म। ऐहिक आमुष्मिक साधारणफलकं यथा वायव्यं श्वेतमालभेद भूतिकामः इति। भूत्यादि फलकम् इत्यत्र अन्यत्र विस्तरः। वायुव्यादि यागाः ये सन्ति ऐश्वर्यफलकाः, ते ऐहिकलोकेपि फलमिच्छन्ति, इहलोकेपि फलं यच्छन्ति, परलोकेपि आमुष्मिकेपि फलं यच्छन्ति इत्यतः एतादृशं कर्म ऐहिक आमुष्मिक फलजनकं कर्म भवति। एतादृशकर्मणः विचारः भाष्यादिषु, भाट्टदीपिकादिषु, शास्त्रदीपिकादिषु वर्तते इति उक्त्वा सम्प्रति प्रतिपत्तिकर्म विचारं समाप्य विरम्यते।